श्रीगुरुभ्यो नमः। ऐं ह्रीं श्रीं ध्यायेन्निरामयं वस्तु जगत्त्रयविमोहिनीम् अशेषव्यवहाराणां स्वामिनीं सविदं पराम् उद्यत्सूर्यसहस्राभां दाडिमीकुसुमप्रभां जपाकुसुमसङ्काशां पद्मरागमणिप्रभां स्फुरत्पद्मनिभां तप्तकाञ्चनाभां सुरेश्वरीं रक्तोत्पलदलाकारपादपल्लवराजिताम् अनर्घरत्नखचितमञ्जीरचरणद्वयां पादाङ्गुलीयकक्षिप्तरत्नतेजो विराजितां कदलीललितस्तम्भसुकुमारोरुकोमलां नितम्बबिम्बविलसद्रक्तवस्त्रपरिष्कृतां मेखलाबद्धमाणिक्यकिङ्किणीनादविभ्रमाम् अलक्ष्यमध्यमां निम्ननाभिं शातोदरीं परां रोमराजिलतोद्भूतमहाकुचफलान्वितां सुरत्तनिबिडोत्तुङ्गकुचमण्डलराजिताम् अनर्घमौक्तिकस्फारहारभारविराजितां नवरत्नप्रभाराजद्ग्रैवेयकविभूषणां श्रुतिभूषामनोरम्यकपोलस्थलमञ्जुलाम् उद्यदादित्यसङ्काशताटङ्कसुमुखप्रभां पूर्णचन्द्रमुखीं पद्मवदनां वरनासिकां स्फुरन्मदनकोदण्डसुभ्रुवं पद्मलोचनां ललाटपट्टसम्राजद्रत्नाढ्यातिलकाङ्कितां मुक्तामाणिक्यघटितमुकुटस्थलकिङ्किणीं स्फुरच्चन्द्रकलाराजन्मुकुटां च त्रिलोचनां प्रवालवल्ली विलसद्बाहुवल्ली चतुष्टयाम् इक्षुकोदण्डपुष्पेषु पाशाङ्कुशचतुर्भुजां सर्वदेवमयीं ममां सर्वसौभाग्यसुन्दरीं सर्वतीर्थमयीं दिव्यां सर्वकामप्रपूरिणीं सर्वमन्त्रमयीं नित्यां सर्वागमविशारदां सर्वक्षेत्रमयीं देवीं सर्वविद्यामयीं शिवां सर्वयागमयीं विद्यां सर्वदेवस्वरूपिणीं सर्वशास्त्रमयीं नित्यां सर्वागमनमस्कृतां सर्वाङ्गायमयीं देवीं सर्वायतनसेवितां सर्वानन्दमयीं ज्ञानगह्वरां सविदं परां एवं ध्यायेत् परामम्बां सच्चिदानन्दरूपिणीम्